स्तोकस्तोकनिरुध्यमानमृदुलप्रस्यन्ति मन्दस्मितं प्रेमोद्भेदनिरर्गलप्रसृमरा प्रव्यक्तरोमोद्गमम्। स्त्रोतस्त्रोत्रमनोहरव्रजवधू लीलामिधो जल्पितं मिथ्यास्वापमुपास्महे भगवतः क्रीडानिमीलदृशः। विचित्रपत्राङ्कुरशालिबालास्तनान्तरं मौनिमनोन्तरं वा अपास्य वृन्दावनपादपास्यम् उपास्यमन्यन्न विलोकयामः। सार्धं समृद्धैरमृतायमानैः आध्यायमानैर्मुरलीनिनादैः मूर्धाभिषिक्तं मधुराकृतीनां बालं कदा नाम विलोकयिष्ये। शिशिरीकुरुते कदानुनः शिखिपिञ्चाभरणा शिशिर्दृशोः युगलं विगलन्मधुद्रवा स्मितमुद्रा मृदुना मुखेन्दुना। कारुण्यकर्भुरकटाक्षनिरीक्षणेन तारुण्यसंवलितशैशववैभवेन आपुष्णता भुवनमद्भुतविभ्रमेण श्रीकृष्णचन्द्रशिशिरीकुरुलोचनं मे। कदा वा काळिन्दीकुवलयदलश्यामलतराः कटाक्षा लक्ष्यन्ते किमपि करुणावीचिनिचिताः। कदा वा कन्दर्पप्रतिभटजटाचन्द्रशिशिराः किमप्यन्तस्तोषं ददति मुरलीकेळि निनदाः। अधीरामालोकितमाद्रजल्पितं कथञ्च गम्भीरविलासमन्धरम् अमन्दमालिङ्गितमाकुलोन्मद स्मितं च तेनाथ वदन्ति गोपिकाः। अस्तोकस्मितभरमायतायताक्षं निःशेषस्तनमृदितं व्रजाङ्गनाभिः निःसीमस्तबकितनीलकान्तिधारं दृश्यासं त्रिभुवनसुन्दरं महस्ते। मयि प्रसादं मधुरैः कटाक्षैः वंशीनिनादानुचरैर्विधेहि त्वयि प्रसन्ने किमिहापरैर्नः त्वय्यप्रसन्ने किमिहापरैर्नः। निबद्धमुग्धाञ्जलिरेष याचे निरीन्द्र।